नमस्ते गणपतये। ओम गाते। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि सत्यं वच्मि, अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचां नवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्धातात् अवधातारात् अवसर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वं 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 आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वज्जायते, सर्वं जगदिदं तत्त्वतिष्ठति, सर्वं जगदिदं त्वयि लयेमिष्यसि, त्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारोऽधित्योऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मं त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं भूर्भुवस्वरोम्। गणादिं पूर्व उच्चारं वर्णादि तदनन्तरम् अनुस्वार परतरः अर्धेन्द्रु अर्धेन्द्रुनिसितं तारेण रुद्धम् एतत्त्वं मनस्पूर्वं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरोत्तर बिन्दु उत्तररूपं नादसन्धानं संहिता संधिः शेषा गणेश विद्या गणक ऋषिः निच्छद्र गायत्री छन्दः गणपतिर्देवतः। ओम गण गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टोदौ प्रकृते पुरुषोत्परम् एवं ध्यायन्ति यो नित्यं स योगिनो वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलंबोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण दादा। ओम नमस्ते गणपते त्वमेव प्रत्यक्ष तत्त्वमसि, त्वमेव केवल कर्तासि, त्वमेव केवल धर्तासि, त्वमेव केवल हर्तासि, त्वमेव सर्वखलिदं ब्रह्मासि, त्वं साक्षात्मासि नित्यम्। वृत्तं वच्मि सत्यं वच्मि, अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवं शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरार्तात् अवदक्षिणार्तात् अवचोदार्तात् अवधरार्तात् सर्वतो मा पाहि पाहि समन्तात्। त्वं वाग्मयस्तं चिन्मयस्तं त्वम् आनन्दमयस्तं तं ब्रह्मामयं, त्वं सच्चिदानन्द द्वितीयोऽसि, त्वं प्रत्यक्ष ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदीदं तत्त्वजायते, सर्वजगदीदं त्वयि तत्त्वतिष्ठति, सर्वजगदीदं त्वयि लयिष्यति, सर्वजगदीदं त्वयि प्रत्ययति। त्वं भूमिरापो निलो नमः, त्वं चात्वारि वाक्परदानि, त्वं गुणत्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकं, त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्तं त्वं रुद्रस्तं त्वं इन्द्रस्तं त्वं अग्निस्तं त्वं वायुस्तं त्वं सूर्यमास्तं त्वं चन्द्रमास्तं ब्रह्मा भूर्भुवस्वरूपम्। गणादि पूर्वमूर्छादं वर्णादि तदनन्तरम् अनुस्वारं परम्परः अर्धेन्दुलुसितं तारेण वृत्तम् एतत्त्वमनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार पश्चात् रूपम् बिन्दुरूपं नाद संधानं
संहिता संधि शेषा गणेश विद्या गणकृषि विश्रुत गायत्री छंद गणपती देवता। ओम गण गणपते नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमुकुशधारिणं व्रजचवर्तं हस्ते ब्रह्माणं मुषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पे सुपूजितं भक्तानुकम्पिं देवै जगत्कारकं अच्युतम् अविर्भूतो चतुष्टोदो प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिन वरहा। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तुते लंबोदर एकदंताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। करू सुरुवात. होते. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वैखिलविदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तरात्तात अवचोर्ध्वात् अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवधरात्तात सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादिं पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वाराश्चात्यरूपम् बिन्दुरोत्तररूपम् नादसन्धानं संहिता संधिः सैषा गणेश विद्या गणपुरुषी विच्युत गायत्री छन्दः गणपतिर्देवता। ओम यम गणपतये नमः। एकदन्ताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तै चतुर्हस्तं पाशकमूषकधारणं हृदये च वरदं हस्तौ बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमुच्यतम् आविर्भूते च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुतानमव शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दातिथीयोऽसि
त्वं सत्प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि प्रलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितियोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायान्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरोम गणा गणादिं पूर्वमुच्चाय वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेदुलसितं तारेण रुद्रम् एतत्तवम् अनुस्वरूपं रकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादत्सन्धानं संहिता सन्धिः तैषा गणेशविद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता ओम गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं सतम् आविर्भूतं च श्रेष्ठादौ प्रकृतैः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम गणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसीतं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निच्रुत गायत्री छन्दः गणपतिर्देवता ओम गणपतिये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये
नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। जय श्री कृष्ण। जय श्री ओम कृष्ण नमस्ते दादा। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं भूतं वच्मि सत्यं वच्मि। अवत्वाम् अवत्वां माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमौ शिष्यम् अवपच्यतात् अवपुरस्तात् अवत्तरातात् अवदक्षिणात्तात् अवचोद्धातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वयि वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दविषयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वै जगदिदं त्वत्तो जायते सर्वै जगदिदं तत्प्रतिष्ठति सर्वै जगदिदं त्वयि लयमिष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारः कुतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वयि योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरमरूपम् अनुस्वाराच्चान्तरूपम् बिन्दुत्तररूपम् नादसन्धानं संहिता सन्धिः शेषा गणेशविद्या गणकऋषिः निःसृता गायत्री छन्दः गणपतिर्देवता। ओम गं गणपतये नमः। गणादिं पूर्वमुच्चारे वर्णादिं तदनन्तरम् अनुस् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तचतुरहस्तं पाशमङ्कुशधारिणं हृदय च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुयुक्ताङ्ग रक्तपुष्पेषु पुष्पेषु पूजितं भक्तानुकम्पिनं देवं जगत्कारणम् उच्यतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमोस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव। जय श्री कृष्ण। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मास्मि त्वं साक्षादात्मासि नित्यम् रत्तं वच्मि सत्यं वच्मि
अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात अवपुरस्तात अवतुरतात अवदक्षिणतात अवचोर्ध्वतात अवधरतात सर्वतां पाहि पाहिं समन्तात त्वं वाङ्मयं त्वं चिन्मयं हा त्वं मा आनन्दमयं त्वं ब्रह्ममयं हा त्वं सच्चिदानन्ददितयोऽसि त्वं प्रत्यक्षं ब्रह्मास्मि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वे जगति तत्त्वो जायते सर्वे जगति तत्त्वतिष्ठति सर्वे जगति तन्त्वैलयमेषति सर्वे जगति तन्त्वय प्रत्यति त्वं भूमिरापो नलो नीलनभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारोऽसि तिथोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं या योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरम् गणादीं पूर्वमुच्चारे वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वम् अनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तरं रूपं नादसन्धान संहिता संधि शेषा गणेश विद्या गणकऋषिः निःसृत गायत्री छन्दः गणपतिर्देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्ते चतुर्हस्तं पाशाङ्कुशं धारिणम् रद्धं च वरदं हस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धान् लिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादौ प्रकृतिपुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनो वरः नमो व्रातपते नमो गणपते नमः प्रथमपते प्रमथपते नमस्ते तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्ते नमो नमः। जय श्री कृष्ण। जय श्री कृष्ण ताई। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं नित्यं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवोधरातात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वे जगदिदं त्वत्तो जायते सर्वे जगदिदं तत्त्वस्तिष्ठति सर्वे जगदिदं त्वयि लयमेष्यति सर्वे जगदिदं त्वयि प्रत्येति ताई तुमचा आवाज येत नाहीये। रजनी ताई तुमचा आवाज येत नाहीये। सर्वे जगदिदं त्वत्तो जायते सर्वे जगदिदं तत्त्वस्तिष्ठति सर्वे जगदिदं त्वयि लयमेष्यति सर्वे जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः
त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसीतं तारेण रिद्धम् एतत्तव मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुक्तरूपं नादः सन्धानं सहिता संधिः शेषा गणेश विद्या गणकृषिः निचृत गायत्री छन्दः गणपतिर्देवता ओम गण गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्ते चतुर्हस्तं पाशमं कुशधारिणं हृदय च वर्धं हस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पे ससुपूजितं भक्तानुकम्पिनं देवै जगत्कारणम् अच्युतम् अविर्भूतं च सृष्टादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिनो योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लंबोदरा एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं भूतं वच्मि सत्यं वच्मि अत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्वं चिन्मयः त्वमानन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदं तत्तो जायते सर्वं जगदं तत्त्व तिष्ठति सर्वै जगदं तत्त्वयि लयमेष्यति सर्वै जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पुरमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रसीतं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यम रूपम अनुस्वार शांत रूपम बिंदुरुत्तर रूपम नादः संधानम संहिता संधि सैषा गणेश विद्या गणकः ऋषि निचृत गायत्री छन्दः गणपतिर्देवता ओम गण गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पार्श्वं कुशधारिणं हृदयं च वरदं हस्तर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पणे देवं जगत्कारणच्युतम् आविर्भूतें च सृष्टादौ स्वप्रकृते पुरुषात् परम्
एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातप्रते नमो गणपते नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने श्री शिवसुताय वरदमूर्ते नमो नमः। जय श्री कृष्ण दादा। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्धातात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। सर्वं जगवि त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वै जगदिदं तत्त्वो जायते, सर्वै जगदिदं तत्त्वस्तिष्ठति, सर्वै जगदिदं त्वयि लयमेष्यति, सर्वै जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वयि चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधिः। सैषा गणेश विद्या गणकऋषिः निःसृत गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विघ्नहे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शुक्लकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवैं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण।